श्रीविष्णुकवचस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मासेष साई सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मासेष साई सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे
कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिस्थिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मासेस साई सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिस्थिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मासेस साई सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिस्थिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः
नारायणो व्यान्नासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास हन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मा शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मा पदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास हन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मा शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मा पदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास हन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मा शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मा पदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं
सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मा शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिष्ठिताच्छाङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मा शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे
कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिस्थिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः माशेषसायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मा हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधिस्थिताच्छाङ्गभृत् सदा पादो पातु सरोजाङ्घ्रिः जहङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करो मे कालियारात् भुजो भक्तातिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो व्यानासां मे कर्णो केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशासहन्ताव्यान् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिक्षो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः माशेषसायी सर्वेभ्यो व्याधिभ्यो भक्तिवत्सलः पिशाचाग्निजलेभ्यो मामापदेभ्यो पातु वामनः सर्वेभ्यो दुरते भयश्च पातु मा पुरुषोत्तमः इन्द्रं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं श्रीविष्णुकवचस्तोत्रम् सम्पूर्णम्।